देव ताराबलं चन्द्रबलं तदेव विद्याबलं शिवबलं तदेव लक्ष्मीपते ते अन्ध्रयुगं स्मरामि शुभं यो शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सगाप्ते अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्ठी संवत्सराणां मध्ये इदानीं पराभवनाम संवत्सरे उत्तरायणे तदु दक्षिणायने ग्रीष्म ऋतौ मिथुनमासे ग्रीष्म ऋतौ कटकमासे शुक्लपक्षे तृतीयायां तदुपरि चतुर्थ्यां शुभतिथौ वासरः वासरस्तु भृगुवासर युक्तायां मखानक्षत्र युक्तायां विधिपादनामयोग गरजागरण वणिजागरण एवं गुण सगल विशेषेण विचिष्टायाम् अस्यां चतुर्थ्यां शुभतिथौ श्री भगवदाज्ञया भगवते कैंकर्यरूपं विशेषतः वेदवल्ली चतुर्वेद पाठशालायां कौस्तुभनिर्वाहाणां विद्यार्थीनाम् अध्यापकानां धनोपकारीणां धान्योपकारीणां द्रव्योपकारीणां शरीर उपकारीणां सर्वाभीष्ट सिद्ध्यर्थं सर्वमंगल प्राप्त्यर्थं विशेषतः वेदवल्ली चतुर्वेद पाठशालायां कौस्तुभनिर्वाहाणां स्वविद्यालय स्वगृह स्वभूमि प्राप्त्यर्थं सर्वाभीष्ट सिद्ध्यर्थं पाठशाला उपकारीणां सहकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं वेदोक्तं दीर्घमायुषः अभिवृद्ध्यर्थं तन्लग्नापेक्षया आदित्यादीनां नवानां ग्रहाणाम् आनुकूल्य सिद्ध्यर्थं ये ये ग्रहाः शुभयतरस्थानेषु स्थिताः तेषां तासां ग्रहाणाम् अत्यन्त अतिचकित शुभफलप्रसादत्व सिद्ध्यर्थं वेदोक्तं दीर्घमायुषः अभिवृद्ध्यर्थं सर्वाभीष्ट सिद्ध्यर्थं सर्वमंगल प्राप्त्यर्थं वेदवल्ली चतुर्वेद पाठशालायां कौस्तुभनिर्वाहाणां धनकनक वस्तुवाहन लाभकर सिद्ध्यर्थं विद्यार्थी अभिवृद्ध्यर्थं वेदमूर्ति वेदनारायण अनुग्रहेण सर्वमंगल प्राप्त्यर्थं अद्य दिन गोपूजां करिष्ये अपोपस्पृश्य वयं नगानशङ्किनगभातितस्करः नैयामित्राव्यतिरादधर्षते देवाभिश्चयाभिर्यजते ददाति च योगिष्ठाभिः सजते गोपभिः सह नदा अर्वाणेणुकमाटो अश्नुते न सद्यस्कृततिर्मुदयन्ति ता अभि उरुगायमभयन्दस्य तानो गावो मर्तस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छाद गावः सोमस्य प्रथमस्य भक्षः इमाया गावः सजना स इन्द्रः इच्छामे कृता मनसा चिदिन्द्रम् योऽयं गावो मेद यथा कृशञ्चित् अश्लीलं चुक्रुणुता सुप्रतीकम् भद्रं गृहं गृणुत भद्रवाचः बृहद्भावय उच्यते सभासु प्रजापति सूर्यबलं विदन्ति शुक्ला अपस्सु प्रभामे विदन्ति मावस्तेन ईशतमाघशकं सः परियो हृदि रुद्रस्य विञ्जात उपेतमुपवर्चनम् आशुकोशोपवृज्यताम्